इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। लोकसभा निर्वाचनस्य सप्तमचरणाय प्रचाराभियानं सजवं विधीयते। रेमल चक्रवातस्य प्रभावः अद्य रात्रौ बांग्लादेशस्य खेपुपुरायाम् अथ पश्चिमबङ्गालस्य सागरतटे दृष्टिम् आगमिष्यति। अथ वार्ताः विस्तरेण। लोकसभा निर्वाचनस्य सप्तमचरणाय प्रचाराभियानं सजवं विधीयते। भाजपादलस्य वरिष्ठो नेता प्रधानमन्त्री च नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य मिर्जापुरे एकस्यां जनसभायाम् अवोचत् यत् देशस्य जनैः स्पष्टनीतिकारणेन तृतीयवारं भाजपादलस्य नेतृत्वे राष्ट्रियजनतान्त्रिकसंयुतेः प्रशासनविरचनस्य निर्णयः स्वीकृतः। प्रधानमन्त्रिणा उक्तं यत् इण्डी संयुतेः विपक्षिणः प्रधानमन्त्रिपदम् उपहासास्पदं विधातुं प्रयतन्ते। अपि च भाजपाध्यक्षः जेपी नड्डा जहानाबाद क्षेत्रे जनसभायाम् अवोचत् यत् राष्ट्रियजनतान्त्रिकसंयुतिः लोकसभा निर्वाचने प्रबलबहुमतं प्राप्स्यति। अपरत्र कांग्रेस नेता राहुल गान्धी हिमाचलप्रदेशस्य सिरमौर जनपदे एकां जनसभां सम्बोधयन् अवोचत् यत् प्रथमोऽयम् अवसरः यदा कांग्रेस दलं संविधानरक्षायै निर्वाचने प्रयत्नं विदधाति। राजधान्यां नवदिल्ल्यां विवेक विहार क्षेत्रे एकस्मिन् बालचिकित्सालये दुरापादिते अग्निकाण्डे 6 नवजातशिशवः मृत्युमुपगताः, नैके च व्रणिताः। अस्मिन् अग्निकाण्डे 12 शिशवः सुरक्षिताः। अग्निकाण्डस्य कारणानि अधुनापि न ज्ञातानि। घटनायाः सूचना गतरात्रौ 11:30 वादने अग्निशमनविभागेन दूरभाषमाध्यमेन प्राप्ता। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च घटनाम् आलक्ष्य गभीरशोकं प्रकटितवन्तः। अपरत्र गुजरातस्य राजकोटे दुरापादिते अग्निकाण्डे मृतकानां संख्या समेध्य 27 सञ्जाता। घटनायाः अन्वीक्षणाय विशेषान्वीक्षणदलं संघटितम्। अस्मिन् विषये सोमवासरे गुजरातोच्चन्यायालये वादश्रवणं भविष्यति। अत्रान्तरे प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ली गुजरातयोः अग्निघटनयोः मृतकानां परिजनेभ्यः प्रत्येकं परिवाराय साहाय्यम् उद्घोषयत्। प्रधानमन्त्री कार्यालयेन एकस्मिन् सामाजिक सञ्चारपटले प्रोदीरितं यत् प्रधानमन्त्री राष्ट्रिय साहाय्य कोषात् 2 लाख रूप्यकाणाम् अनुग्रहराशिः मृतकानां परिजनेभ्यः प्रदास्यति। सममेव व्रणितेभ्यः 50,000 रूप्यकाणि प्रदास्यन्ते। पश्चिमबंगाल प्रशासनेन रेमल चक्रवातं सम्मुखीकर्तुं सर्वविधोपायाः विहिताः सन्ति। रेमल चक्रवातः सम्प्रति प्रबल चक्रवातरूपेण परिवर्तितः। अस्य प्रभावः अद्य रात्रौ बांग्लादेशस्य खेपुपुरायाम् अथ पश्चिमबंगालस्य सागरतटे दृष्टिम् आगमिष्यति। अरब भाषायाः रेमल इति शब्दस्य अर्थः पालुका वर्तते। अयं हि प्रथमः चक्रवातः अस्ति यत् प्राविट्कालात् पूर्वं बंगालखात्याम् आगमिष्यति। भारतीय ऋतुविज्ञान विभागेन पश्चिमबंगालस्य तटवर्ती जनपदेषु ओडिशायाम् उत्तरभागे अद्य श्वः च प्रबलवृष्टेः संभावना प्रकटितास्ति। सममेव असमे, मेघालये च वृष्ट्या सह मणिपुरे, नागालैण्डे, अरुणाचलप्रदेशे, त्रिपुरायां च प्रबलवृष्टेः अनुमानः व्यक्तीकृतः। अत्रान्तरे कोलकाता विमानपत्तन प्राधिकरणेन अद्य मध्याह्नात् 21 होरावधये कोलकाता विमानपत्तने विमानसञ्चालनं स्थगितम्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रशासनेन दूरभाषमाध्यमेन अन्ताराष्ट्रियं छद्मव्यवहारं निवारयितुं दूरसञ्चारसेवाप्रदातृभ्यः निर्देशाः प्रदत्ताः। सञ्चारमन्त्रालयेन प्रोक्तं यत् छलिनः भारतीय नागरिकान् वञ्चितुं
अन्ताराष्ट्रियदूरभाषसङ्ख्यानां प्रयोगं कुर्वन्ति। अनेन माध्यमेन ते अन्तर्जालीयापराधघटनाः वित्तीयापराधान् च कुर्वन्ति। एतासां घटनानां निवारणाय दूरसञ्चारविभागेन दूरभाषोपभोक्तृभ्यः एका प्रणाली विनिर्मितास्ति। दूरभाष उपभोक्तॄणां दूरभाषेषु एतादृशम् अन्ताराष्ट्रियछद्मदूरसञ्चारं निवारयितुं दूरसञ्चारसेवासमवायेभ्यः निर्देशाः प्रदत्ताः। भारतीयहजयात्रिणः अद्य हजयात्रायै जेद्दाह विमानपत्तनं प्राप्ता। अयं प्रथमः अवसरः यदा इमे हजयात्रिणः बसयानस्य स्थाने रेलयानेन मक्काक्षेत्रं प्रस्थिताः। जद्दाह स्थले भारतस्य महावाणिज्यदूतावासेन सऊदी अरबस्य सम्बद्ध अधिकारिभिः सह भारतीयहजयात्रिभ्यः अयं सौविध्यं सुलभायितम्। अनुमानम् अस्ति यत् अस्मिन् वर्षे 32,000 भारतीयहजयात्रिणः विशेषसेवायाः उपयोगं करिष्यन्ति। प्रप्रथमं भारतीयहजयात्रिभ्यः भारतीयदूतावासस्य अधिकारिणः सऊदी अरबस्य च सम्बद्धाधिकारिणः मक्काक्षेत्रं प्राप्ताः। चलच्चित्रनिर्देशिका पायल कपाडिया ऐतिह्यं विरच्य प्रथमा भारतीया संवृत्ता, यया कान्स् चलच्चित्रमहोत्सवे ग्रैंड पिक्स इत्याख्यः पुरस्कारः विजितः। गुरुवासरे रात्रौ प्रदर्शितेन चलच्चित्रेण द्वितीये क्रमे अयं पुरस्कारः प्राप्तः। अवधेयं यत् 30 वर्षेषु अयं प्रथमः अवसरः यदा कस्याः अपि भारतीयमहिलाचलच्चित्रनिर्देशिकायाः चलच्चित्रम् अस्मिन् महोत्सवे प्रदर्शितम्। एतत् चलच्चित्रं प्रभा नाम्न्याः परिचारिकायाः जीवनसम्बद्धं वर्तते। अस्मिन् एव चलच्चित्रमहोत्सवे अभिनेत्री अनसूया सेनगुप्ता उत्तम अभिनयाय पुरस्कारविजेत्री प्रथमा भारतीया अभिनेत्री संवृत्ता। तया अयं पुरस्कारः द सेमलेस इत्यस्मिन् चलच्चित्रे अनसर्टेन रिगार्ड्स श्रेण्यां प्राप्तः। भारतस्य सिमरन शर्मा जापानस्य कोबे नगरे अनुवर्तमानायां विश्व पैरा एथलेटिक् चैम्पियनशिप स्पर्धमालायां स्वर्णपदकं विजितवती। सिमरनेन ह्यः महिलानां 200 मीटर T12 इति स्पर्धायां 2:4.95 फलसमये स्वीय सर्वश्रेष्ठ प्रदर्शनेन स्वर्णपदकं विजितम्। भारतेन विश्व पैरा एथलेटिक्स चैम्पियनशिप स्पर्धायां 6 स्वर्णपदकानि समेत्य 17 पदकानि विजितानि। अंकतालिकायां भारतं 6ठे क्रमे विद्यते। IPL क्रिकेट स्पर्धामालिकायां निर्णायके द्वन्द्वे अद्य कोलकाता नाइट राइडर्स दलं सनराइजर्स हैदराबाद दलेन सह क्रीडिष्यति। एषा निर्णायका स्पर्धा चेन्नई नगरस्थे MA चिन्नास्वामी क्रीडाङ्गणे भविष्यति। भारतीय समयानुसारेण सायं 7:30 स्पर्धेयम् आरप्स्यते। अन्ते मुख्यवार्ताः पुनरेकवारम्। लोकसभा निर्वाचनस्य सप्तमचरणाय प्रचाराभियानं सजवं विधीयते। रेमल चक्रवातस्य प्रभावः अद्य रात्रौ बांग्लादेशस्य खेपुपुरायाम् अथ पश्चिमबंगालस्य सागरतटे दृष्टुम् आगमिष्यति। गुजरातस्य राजकोटे दुरापादितस्य अग्निकाण्डस्य अन्वीक्षणाय विशेषान्वीक्षणदलं संघटितम्। गुजरातोच्चन्यायालये च भविष्यति वादश्रवणम्। राजधान्यां नवदिल्ल्यां विहारक्षेत्रे एकस्मिन् बालचिकित्सालये दुरापादितायाम् अग्निदुर्घटनायां 6 शिशवः मृत्युमुपगताः इति वार्ताः।